नम सर्वेभ्यः प्रतिदिनं श्रूयतां मूलम् इति कार्यक्रमे सर्वेषां स्वागतम्। मम नाम राधिका, अहं न्यूयार्क्तः कार्यकर्त्री अस्मि। ध्येयमन्त्रेण आरम्भं कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्, संस्कृतस्य सदा भक्तो, वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा, संरक्ष्य ननु कुर्याम विश्वं शान्ति समन्वितम्। ओ श्रूयते खलु? आमां श्रूयते। धन्यवादः महोदय। अस्तु, अमरकोशः इति ग्रन्थं पठामः। प्रथमं वर्गविवरणानि एवं सन्ति। प्रतिदिनं भवति वर्गः नववादनतः सार्धनववादन उपसार्धनववादनपर्यन्तं भवति। न्यूयार्क् समये, ईस्ट् कोस्ट् समये एव भवति। फ्री कान्फरेन्स् काल् माध्यमेन प्रतिदिनं उपदशान् श्लोकान् शृणुमः इति उद्देशः। ध्वनिमुद्रणं त्रिवारं शृणुमः, म्यूट् मध्ये स्थित्वा अनुवदामः च। प्रतिश्लोके पदानि कानि सन्ति इति अपि पश्यामः। प्रथमं नामलिङ्गानुशासनं नाम अमरकोशः मङ्गलाचरणम् उक्त्वा आरम्भं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्य नघागुणाः, सेव्यतामक्षयो धीरा सश्रियै चामृताय च। प्रथमे काण्डे प्रथमे स्वर्गवर्गे सप्ताशीतिश्लोकाः सन्ति। इदानीं श्लोकं प्रति गच्छामः वयम्। गतवर्गस्य श्लोकमेकं श्रुत्वा अग्रे गच्छामः। नीलाम्बरो रौहिणेयः, तालाङ्को मुसलीहली, संकर्षण श्रीरपाणिः, कालिंदी भेद। स्क्रीन न दृश्यते भगिनी। अस्तु, इदानीमेव इदानीं दृश्यते वा? आमां दृश्यते। अस्तु, पुनरेकवारं शृणुमः। नीलाम्बरो रौहिणेयः, तालाङ्को मुसलीहली, संकर्षणश्रीरपाणिः, कालिन्दी भेदनो बलः, मदनो मन्मथो मारः, प्रद्युम्नो मीनकेतनः, कन्दर्पो दर्पकोनङ्गः, कामः पञ्चशरस्मरः। पुनः शृणुमः। मदनो मन्मथो मारः, प्रद्युम्नो मीनकेतनः, कन्दर्पो दर्पकोनङ्गः, कामः पञ्चशरस्मरः। इदानीं पश्यामः कानि कानि पदानि सन्ति इति। प्रथमपदं मदनः, मूलशब्दः मदन, लिङ्गं पुल्लिङ्गम्, अन्तव्यवस्था
अकारान्तः अतः अकारान्त मदन शब्दस्य अर्थः अस्ति कामदेवः इति द्वितीयम् अस्ति अकारान्त पुल्लिंग मन्मत शब्दः पदमस्ति मन्मतः अकारान्त पुल्लिंग मार शब्दः अकारान्त पुल्लिंग प्रद्युम्नः इति पदम् पदमस्ति प्रद्युम्नः मूल मूल शब्दः प्रद्युम्न अकारान्त पुल्लिंग मीनकेतन पदमस्ति मीनकेतनः अग्रे अस्ति कन्दर्प मूलपदम् मूलशब्दः पदमस्ति कन्दर्पः अकारान्त पुल्लिङ्गशब्दः अग्रे अस्ति दर्पकः अनङ्कः कामः अर्थः अस्ति कामदेवः पुनरेकवारं शृणुमः मदनो मन्मथो मारः प्रद्युम्नो मीनकेतनः कन्दर्पो दर्पकोऽनङ्गः कामः पञ्चशरस्मरः अग्रे शम्बरारिर्मनसिजः कुसुमेषु अनन्यजः पुष्पधन्वारतिपतिः मकरध्वज आत्मभोः शम्बरारिर्मनसिजः कुसुमेषु अनन्यजः पुष्पधन्वारतिपतिः मकरध्वज आत्मभोः पदानि पश्यामः इकारान्त पुल्लिङ्ग शम्बरारी शब्दः पदमस्ति शम्बरारिः विसर्गसहितं भवति अग्रे अकारान्त पुल्लिङ्ग मनसिज शब्दः मनसिजः इति पदं भवति अकारान्त पुल्लिङ्ग कुसुमेषु उकारान्त क्षम्यताम् उकारान्त पदं कुसुमेषुः इति अकारान्त पुल्लिङ्ग अनन्यज अनन्यजः इति पदं भवति नकारान्त पदं पुष्पधन्वन् इति पुष्पधन्वा इति पदं सम्भवति इकारान्त रतिपति पुल्लिङ्गपदं रतिपतिः अकारान्त पुल्लिङ्ग मकरध्वज इति मूलशब्दः मकरध्वजः इति पदं भवति ऊकारान्तः आत्मभू इति मूलशब्दः आत्मभूः इति पदं सम्भवति पुनरेकवारं शृणुमः शम्बरारिर्मनसिजः कुसुमेषु अनन्यजः पुष्पधन्वारतिपतिः मकरध्वज आत्मभोः अरविन्दमशोकं च च्यूतं च नवमल्लिका नीलोत्पलं च पञ्चैते पञ्चबाणस्य सायकाः उन्मादनस्त अरविन्दमशोकं च च्यूतं च नवमल्लिका नीलोत्पलं च पञ्चैते पञ्चबाणस्य सायकाः उन्मादनस्त म्यूट् मध्ये सर्वे वदन्तु अनुवदन्तु अस्तु अत्र अकारान्त नपुंसकलिङ्ग अरविन्द शब्दः अरविन्दम् इति पदम् अकारान्त नपुंसकलिङ्ग अशोकशब्दः अशोकम् इति भवति अकारान्त पुल्लिङ्गं वा नपुंसकलिङ्गं वा च्यूतशब्दः च्यूतम् इति भवति आकारान्त स्त्रीलिङ्ग नवमल्लिका इति शब्दः नवमल्लिका इति पदं भवति अकारान्त नपुंसकलिङ्ग नीलोत्पलशब्दः
नीलोत्फलम् इति भवति। अर्थः अस्ति कामबाणः। अन्तिमपदम् अकारान्त पुल्लिङ्ग पञ्चबाण शब्दः पञ्चबाणः इति पदं भवति। अर्थः अस्ति कामदेवः। पुनरेकवारं शृणुमः, म्यूट् मध्ये अनुवदन्तु। अरविन्दमशोकं च चूतं च नवमल्लिका नीलोत्पलं च पञ्चैते पञ्चबाणस्य सायकाः। आपनश्च शोषणस्तम्भनस्तथा सम्मोहनश्च कामस्य पञ्चबाणाः प्रकीर्तिताः इति समापयामि। अस्तु, पुनरेकवारम्। आपनश्च शोषणस्तम्भनस्तथा सम्मोहनश्च कामस्य पञ्चबाणाः प्रकीर्तिताः। अस्तु, इदानीम् अकारान्त पुल्लिङ्ग उन्मादन शब्दः उन्मादनः। अकारान्त पुल्लिङ्ग तापन शब्दः तापनः। अकारान्त पुल्लिङ्ग शोषण शब्दः शोषणः भवति। अकारान्त पुल्लिङ्ग स्तम्भन शब्दः स्तम्भनः भवति। अकारान्त पुल्लिङ्ग सम्मोहन शब्दः सम्मोहनः भवति। अकारान्त पुल्लिङ्ग कामशब्दः कामः इति भवति। कामबाणः इति अर्थः अस्ति अन्तिमपदस्य अर्थः कामदेवः इति। पुनरेकवारं शृणुमः। आपनश्च शोषणस्तम्भनस्तथा सम्मोहनश्च कामस्य पञ्चबाणाः प्रकीर्तिताः। ब्रह्मसूरविश्वकेतु स्यात् अनिरुद्ध उषापतिः लक्ष्मीः पद्मालया पद्मा कमला श्रीर्हरिप्रिया। इन्द्रसूरविश्वकेतु स्यात् अनिरुद्ध उषापतिः लक्ष्मीः पद्मालया पद्मा कमला श्रीर्हरिप्रिया। पदानि पश्यामः। ऊकारान्त पुल्लिङ्ग ब्रह्मासु ब्रह्मासूः इति भवति। उकारान्त पुल्लिङ्ग विश्वकेतु शब्दः विश्वकेतुः इति भवति। अर्थः अस्ति कामदेवः। अकारान्त पुल्लिङ्ग अनिरुद्ध शब्दः अनिरुद्धः इति भवति। इकारान्त पुल्लिङ्ग उषापति शब्दः उषापतिः इति पदं भवति। अर्थः अस्ति अनिरुद्धः इति। अग्रे ईकारान्त स्त्रीलिङ्ग लक्ष्मी शब्दः लक्ष्मीः भवति। आकारान्त स्त्रीलिङ्ग पद्मालया पद्मालया एव भवति। आकारान्त स्त्रीलिङ्ग पद्मा शब्दः पद्मा एव भवति। आकारान्त स्त्रीलिङ्ग कमला शब्दः कमला एव भवति। ईकारान्त स्त्रीलिङ्गं भवति। ईकारान्त स्त्रीलिङ्ग श्री शब्दः श्रीः इति भवति। आकारान्त स्त्रीलिङ्ग हरिप्रिया शब्दः हरिप्रिया इति भवति। अर्थः अस्ति लक्ष्मी लक्ष्मीः इति। पुनरेकवारं शृणुमः। असूरविश्वकेतु स्यात् अनिरुद्ध उषापतिः लक्ष्मीः पद्मालया पद्मा कमला श्रीर्हरिप्रिया। अग्रे गच्छामः।
क्षीरालोकमाता मा क्षीरोदतनया रमा भार्गवीलोकजननी क्षीरसागरकन्यका। पुनरेकवारं म्यूट मध्ये पुनः वदन्तु अनुवदन्तु मिलित्वा वदामः। क्षीरालोकमाता मा क्षीरोदतनया रमा भार्गवीलोकजननी क्षीरसागरकन्यका। इदानीं पदानि पश्यामः। आकारांत स्त्रीलिंग इंदिरा शब्दः इंदिरा एव भवति। ऋकारांत स्त्रीलिंग लोकमात्र शब्दः लोकमाता भवति। आकारांत स्त्रीलिंग मा शब्दः मा एव। आकारांत स्त्रीलिंग क्षीरोदतनया शब्दः क्षीरोदतनया भवति। आकारांत स्त्रीलिंग रमा शब्दः रमा एव। ईकारांत स्त्रीलिंग भार्गवी शब्दः भार्गवी एव। ईकारांत स्त्रीलिंग लोकजननी शब्दः लोकजननी एव। आकारांत स्त्रीलिंग क्षीर सागर कन्यका क्षीर सागर कन्यका एव एव भवति। नाम अर्थः अस्ति लक्ष्मीः एव। पुनरेकवारं शृणुमः। क्षीरालोकमाता मा क्षीरोदतनया रमा भार्गवीलोकजननी क्षीरसागरकन्यका। शंखो लक्ष्मीपते पांचजन्यश्चक्रं सुदर्शनम् कौमोदकी गदा खड्गः नन्दकः कौस्तुभो मणिः। शंखो लक्ष्मीपते पांचजन्यश्चक्रं सुदर्शनम् कौमोदकी गदा खड्गः नन्दकः कौस्तुभो मणिः। पदानि पश्यामः। इकारांत पुल्लिंग लक्ष्मीपति शब्दः लक्ष्मीपतिः विष्णु अर्थः अस्ति विष्णु लक्ष्मीपतिः विष्णुः। अकारांत पुल्लिंग पांचजन्य शब्दः पांचजन्यः अर्थः अस्ति विष्णुशङ्कः। अकारांत पुल्लिंग अथवा नपुंसकलिंग सुदर्शन शब्दः सुदर्शनः इति भवति विष्णोः चक्रं विष्णुचक्रम्। ईकारांत स्त्रीलिंग कौमोदकी शब्दः कौमोदकी एव भवति विष्णुगदा। अकारांत पुल्लिंग नन्दक शब्दः नन्दकः भवति विष्णुखड्गः। अकारांत पुल्लिंग कौस्तुभ शब्दः कौस्तुभो मणिः विष्णोः मणिः। पुनरेकवारं शृणुमः। शंखो लक्ष्मीपते पांचजन्यश्चक्रं सुदर्शनम् कौमोदकी गदा खड्गः नन्दकः कौस्तुभो मणिः। अग्रे गच्छामः। चापशार्ङ्गं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम् अश्वाश्च शैव्य सुग्रीव मेघपुष्प बलाहकाः चापशार्ङ्गं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम् अश्वाश्च शैव्य सुग्रीव मेघपुष्प बलाहकाः। अकारांत पुल्लिंग शार्ङ्ग शब्दः शार्ङ्गः भवति विष्णुचापः। इकारांत पुल्लिंग मुरारि शब्दः मुरारिः इत्युक्ते विष्णोः नाम विष्णुः।
उकारान्त पुल्लिंग श्रीवत्स शब्दः श्रीवत्सः भवति विष्णुलाञ्छनम्। अकारान्त पुल्लिंग शैव्य शब्दः शैव्यः भवति अश्वः विष्णोः अश्वः। अकारान्त पुल्लिंग सुग्रीव शब्दः सुग्रीवः विष्णोः अश्वः। अकारान्त पुल्लिंग मेघपुष्प शब्दः मेघपुष्पं नपुंसकलिङ्गपदम् नपुंसकलिङ्गपदम् विष्णोः अश्वः विष्णोः अश्वः। अकारान्त पुल्लिंग बलाहक शब्दः बलाहकः इति भवति विष्णोः अन्य अश्वः। पुनरेकवारं शृणुमः। चापशार्ङ्गं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम् अश्वाश्च शैव्य सुग्रीव मेघपुष्प बलाहकाः। सारथ्यदारुको मन्त्री युद्धवश्चानुजो गदः गरुत्मान् गरुडस्तार्क्ष्यः वैनतेयः खगेश्वरः। सारथ्यदारुको मन्त्री युद्धवश्चानुजो गदः गरुत्मान् गरुडस्तार्क्ष्यः वैनतेयः खगेश्वरः। अकारान्त पुल्लिंग दारुक शब्दः दारुकः विष्णोः सारथिः। अकारान्त पुल्लिंग उद्धव शब्दः उद्धवः विष्णोः मन्त्रिः। अकारान्त पुल्लिंग गद शब्दः गदः कृष्णानुजः। तकारान्त पुल्लिंग गरुडत्मत् शब्दः गरुत्मान् गरुत्मत् शब्दः गरुत्मान् गरुडः। अकारान्त पुल्लिंग गरुड शब्दः गरुडः। अकारान्त पुल्लिंग तार्क्ष्य शब्दः तार्क्ष्यः। अकारान्त पुल्लिंग वैनतेय शब्दः वैनतेयः। अकारान्त पुल्लिंग खगेश्वर शब्दः खगेश्वरः अर्थः अस्ति गरुडः। एतानां पदानां समानार्थः गरुडः। पुनरेकवारं शृणुमः। सारथ्यदारुको मन्त्री युद्धवश्चानुजो गदः गरुत्मान् गरुडस्तार्क्ष्यः वैनतेयः खगेश्वरः। नागान्तको विष्णुरथः सुपर्णः पन्नगाशनः शम्भुरीशः पशुपतिः शिवशूली महेश्वरः। नागान्तको विष्णुरथः सुपर्णः पन्नगाशनः शम्भुरीशः पशुपतिः शिवशूली महेश्वरः। अकारान्त पुल्लिंग नागान्तक शब्दः नागान्तकः। अकारान्त पुल्लिंग विष्णुरथ शब्दः विष्णुरथः। अकारान्त पुल्लिंग सुपर्ण शब्दः सुपर्णः। अकारान्त पुल्लिंग पन्नगाशन शब्दः पन्नगाशनः अर्थः अस्ति गरुडः। उकारान्त पुल्लिंग शम्भु शब्दः शम्भुः। अकारान्त पुल्लिंग ईश शब्दः ईशः। इकारान्त पुल्लिंग पशुपति शब्दः पशुपतिः।
अकारान्त पुल्लिंग शिव शब्द शिव नकारान्त पुल्लिंग शूलिन शब्द शूली अकारान्त पुल्लिंग महेश्वर शब्द महेश्वर पदानां नाम अर्थः अस्ति शिवः पुनरेकवारं शृणुमः नागान्तको विष्णुरथः सुपर्णः पन्नगाशनः शम्भुरीशः पशुपतिः शिवशूली महेश्वरः अस्तु इदानीं अत्र गच्छामः पुनरेकवारं दर्शयामि प्रथमम् अहं न दर्शितवती श्रूयतां मूलं कार्यक्रमे सर्वेषां स्वागतम् अनन्तरं वयं ध्येयमन्त्रं पठितवन्तः विवरणानि वर्गस्य विवरणानि एवं सन्ति प्रतिदिनं भवति म्यूट् मध्ये स्थित्वा अनुवदामः यस्य ज्ञानदयासिन्धोः इति मङ्गलाचरणम् उक्त्वा आरम्भं कृतवन्तः वयम् इदानीं शान्तिमन्त्रम् उक्त्वा समापयामः क्षम्यताम् अहं पूर्वं स्क्रीन् शेर् न कृतवती अस्तु ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्ति।